सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सः कश्चन ग्रामः। तत्रत्याः सर्वे कृषिकाः कृष्या सह गोपालनमपि कुर्वन्ति स्म। क्षीरविक्रयणमपि तेषाम् आयस्य प्रमुखम् अङ्गम्। तेषु केचन विष्णुपूजकाः, अन्ये केचन शिवपूजकाः, इतरे केचन आञ्जनेयभक्ताः, अपरे केचन शक्तिपूजकाः। स्वस्य स्वस्य आराध्यदेवस्य एव श्रेष्ठता इति सर्वेषां चिन्तनम्। कदाचित् कश्चन सन्यासी तं ग्रामम् आगतवान्। पञ्चशाः प्रमुखाः तं दृष्ट्वा मतश्रेष्ठताविषये तं पृष्टवन्तः। सन्यासी मन्दहासं प्रकटय्य अवदत्, भवन्तः सर्वे क्षीरविक्रयिकाः ननु? कस्य गृहे कति धेनवः सन्ति? कः क्षीरं क्षीरकेन्द्रं प्रति कथं नयति इति वदता इति। मम गृहे 50 धेनवः सन्ति। अहं जीप् यानेन क्षीरं नयामि इति अवदत् एकः। मम गृहे 10 धेनवः सन्ति। द्विचक्रिकया अहं क्षीरं नयामि इति अवदत् अपरः। मम गृहे तु धेनुत्रयमस्ति। पादाभ्यां गत्वा अहं क्षीरं प्रापयामि इति अवदत् अन्यः। क्षीरकेन्द्रं किं क्रियते? धनं केन आधारेण दास्यते तैः? इति अपृच्छत् सन्यासी। ते तु आदौ मापकसाधनेन क्षीरस्य गुणवत्तां पश्यन्ति। तां गुणवत्ताम् अवलम्ब्य मूल्यमपि निश्चितं भवति इति अवदन् कृषिकः। केन क्रमेण क्षीरम् आनीतम् इत्येतत् किं न परिगणयते तैः? इति अपृच्छत् सन्यासी। नैव, नयनक्रमः तु अस्मदायत्तः। तत्र तेषाम् आस्था किमर्थं स्यात्? गुणवत्तामात्रे तेषाम् आस्था, कश्चन कृषिकः अवदत्। तदा सन्यासिना उक्तम्, अयि सुहृदः, जीवनमपि एवमेव। अस्माकं पूजापद्धतयः, आराध्यदेवाः च विभिन्नाः स्युः, तथापि आराध्यं तत् परमतत्त्वं तु एकमेव। वयं कीदृशाः इति निर्णयति भगवान् अस्मज्जीवनस्य गुणवत्ताम् अनुलक्ष्य। अतः गुणवत्ताप्राप्तौ विशेषावधानं भवेदस्माकं। सच्चिन्तनं, परोपकारः, उदात्ताचारः इत्यादयः जीवने प्राधान्यम् आवहेयुः। मतं, स्वश्रद्धा, पूजाविधानम् इत्यादयः वस्तुतः गौणाः। अतः तद्विषये अधिकचिन्तनम् अकृत्वा जीवनस्य गुणवत्तावर्धनविषये चिन्तयत इति।